सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। भवत्प्रभावा विदुराहि गोपाः तरुप्रभातातिग अत्र गोष्ठे अहेतुम् उत्पादगणं विशङ्ख्य प्रयातुम् अन्यत्र मनो वितेनुः तत्रोपनन्दाभिद गोपवर्य जगौ भवत्प्रेरणयैव नूनम् इदः प्रतीचां विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति। बृहद्वनं तत्खलु नन्दमुख्या विदाय गोष्ठीनम् अदक्षिणेन त्वन्विदत्वज्जननी निविष्टगरिष्ठया नानुगता विचेलुः अनो मनोज्ञध्वनिधेनुपाळी कुरप्रणादान्तरतो वधूभिः भवद्विनोदालपिताक्षराणि प्रपीयन अज्ञायतमार्गदैर्घ्यम् निरीक्ष्य वृन्दावनमीश नन्दत्प्रसूनकुन्दप्रमुखैर्द्रुमौघम् अमोददा शाद्वलसान्द्रलक्ष्म्या हरिण्मणिकुट्टिमपुष्टशोभम् नवागनिर्गूढनिवासभेदेषु अशेषो गोपेषु सुखासितेषु वनश्रियं गोपकिशोरपाळी विमिश्रितः पर्यक् अलोकतास्त्वम् मार्गागतनिर्मलापां मराळकूजाकृतनर्मलापां निरन्तरस्मेरसरोजवक्त्रां कलिन्दकन्यां समलोकयस्त्वम् मयूरकेकाशतलोभनीयं मयूगमालाशबलं मणीनां विरिञ्जलोकस्पृश उच्चशृङ्गैः गिरिं च गोवर्धन ऐक्षतास्त्वं समं ततो गोपकुमारकैस्त्वं समं ततो यत्र वनान्तमागाः ततस्ततस्तां कुटिलाम् अपश्यः कलिन्दजां राघवतीम् इवैकाम् तदा विनेस्मिन् विपिने पशव्ये समुत्सुको वत्सगणप्रचारे चरन् सरामोदकुमारकैस्त्वं समीर गेहादिपपागिरोगात् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।